శర్మ గారు విచ్చేస్తున్నారు. ఇంతటి అపూర్వమైన కార్యక్రమాన్ని వేద పఠనంతో ప్రారంభించవలసిందిగా శ్రీ మహాయోగిని మాణిక్యేశ్వరి వేద పాఠశాల వేద విద్యార్థులను కోరుతున్నాం. వేద పఠనం. श्री गणेश शारदा गुरुभ्यो नमः। हरः ओम। यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संस्मरणात् पुंसां सर्वतो जयमंगलम्। लाभस्तेषां जयस्तेषां कृतस्तेषां पराभव। एषामिन्देवरस्यामो हृदयस्थो महेश्वरः। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ओम नमो धर्मदेवाय भोगमोक्षैकहेतवे सनातनाय दिव्याय संसारार्णवसेतवे। महाशक्तिर्महामाते महायोगनिवासिनी महामोक्षप्रदे देवी माणिकेश्वरी रक्षमां। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वाणीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम हिरण्यशृंगं वरुणं प्रपद्ये तीर्थं मे देहि याचितः। यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः। यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतो तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः। सुमित्रा न आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्यो स्वान्द्वेष्टियं च वयं विष्मः। नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्ये नमोऽभ्यः। यदपां क्रूरं यदमेध्यं यदशान्तं तदपगच्छतात्। अत्याशनादति पाणाद्यश्च उग्रात् प्रतिग्रहात्। तन्मे वरुणो राजा पाणिना ह्यवमर्षतु। सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः। नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलोकताम्। इमं मे गङ्गे यमुने सरस्वती श्रुतुस्त्वमगुंस च तापरुष्या। असग्न्या मरुद्रुधे वितस्तयार्जीकीये सुषोमया। ऋतं च सत्यं चाभिधातपसोऽध्यजायत। ततो रात्रिरजायत ततः समुद्रो अर्णवः। समुद्रादर्णवादति संवत्सरो अजायत। अहोरात्राणि विदधद्विश्वस्य विशतो वशी। सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत्। दिवं च पृथिवीं चान्तरिक्षमथो सुवः। यत्पृथिव्यागुं रजस्वमान्तरिक्षे विरोहसि। इमागुंस्तदापो वरुणः पुरात्वघमर्षणः। एष भूतस्य भव्ये भुवनस्य गोप्ता।
एष पुण्यकृतां लोकानेष मृत्योर्हिरण्मयम् ध्यावा पृथिव्योर्हिरण्मयगुं सद्गुं श्रितगुं सुवः सनस्वस्तगुं शिशाधे आर्द्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं मां जुहोमि स्वाहा अकार्यकार्यवकीर्णि स्तेनो भ्रूणः गुरुतल्पकः वर्णोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रवदन्ति धीराः पुनन्तु ऋषयः पुनन्तु वसवः पुनातु वरुणः पुनात्वघमर्षणः आक्रान् समुद्रः प्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत् सोमो वावृधेषु वान इन्दुः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ कृष्णः करोति करोति कृष्णः कृष्णः करोति कल्याणं कल्याणं करोति कृष्णः कृष्णः करोति कल्याणं करोति कल्याणं कल्याणं करोति करोति कल्याणं कंस कंस कल्याणं करोति करोति कल्याणं कंस कल्याणं कंस कंस कल्याणं कल्याणं कंस कुंजर कुंजर कंस कल्याणं कल्याणं कंस कुंजर कंस कुंजर कुंजर कंस कंजर कुंजर केसरी केसरी कुंजर कंस कंस कुंजर केसरी कुंजर केसरी केसरी कुंजर कुंजर केसरी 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 कालंदे कलकल कालंदे कालंदे कलकल्लोल कल्लोल कल कालंदे कालंदे कलकल्लोल कलकल्लोल कल्लोल कलकल कल्लोल कोलाहल कोलाहल कल्लोल कलकल कल्लोल कोलाहल कल्लोल कोलाहल कोलाहल कल्लोल कल्लोल कोलाहल कुतूहले कुतूहले कोलाहल कल्लोल कल्लोल कोलाहल कुतूहले कोलाहल कुतूहले कुतूहले कोलाहल कोलाहल कुतूहले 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुवागंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु यप्रचेतसे मेडुष्टमायतव्यसे वोचे वसन्तमगुं हृदे यत् ॐ शान्ति शान्ति शान्तिः क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सदजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभेदमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय ॐ शान्ति शान्ति शान्तिः ॐ स्वस्ति మరి కాసేపట్లో అమ్మవార్లకు కోటి కుంకుమార్చన జరుపుకోనున్న శుభతరుణాన
కార్యక్రమానికి వేద పఠనంతో చక్కటి ఆరంభాన్ని అందించిన హైదరాబాద్ కుకట్పల్లి నుంచి విచ్చేసినటువంటి శ్రీ మహాయోగిని మాణిక్యేశ్వరి వేద పాఠశాల వేద విద్యార్థులకు ధన్యవాదాలు తెలియజేసుకుంటున్నాం. కార్తీక మాసం ప్రదోషకాలం ప్రాంగణంలో కొలువై